श्री सुब्रह्मण्य कवचम्। अस्य श्री सुब्रह्मण्य कवच स्तोत्र महामन्त्रस्य ब्रह्मर्षिः अनुष्टुप् छन्दः। श्री सुब्रह्मण्यो देवता मम सर्वाभीष्ट सिद्ध्यर्थे सुब्रह्मण्य प्रसाद सिद्ध्यर्थे श्री सुब्रह्मण्य कवच स्तोत्र जपे विनियोगः। ओम द्विषड्भुजम् षण्मुखमम्बिकासुतम् कुमारमादित्यसमान तेजसम् वन्दे मयूरासनमग्निसम्भवम् सेनान्यवन्द्याहमभीष्टसिद्धये कनककुण्डलमण्डितषण्मुखम् वनजराजिविराजितलोचनम् निशितशस्त्रसरासनधारिणम् शरवणोद्भवमीशसुतम् भजे। सिन्दूरारुणकान्तिमिन्दुवदनम् केयूरहारादिभिः दिव्यैराभरणैर्विभूषिततनुम् स्वर्गस्थ्यसौख्यप्रदम् अम्भोजाभयशक्तिकुक्कुटधरम् रक्ताङ्गरागोज्ज्वलम् सुब्रह्मण्यमुपास्महे प्रणमताम् भीतिप्रणासोद्यतम्। सुब्रह्मण्यः पुरः पातु सेनानी पातु पृष्ठतः गुहो मे दक्षिणात् पातु वह्निभू पातु वामतः शिरः पातु महासेनः स्कन्दो रक्षेल्ललाटकम् नेत्रे तु द्वादशार्क्षः स्यात् श्रोत्रे रक्षति विश्वभूः मुखम् मे षण्मुखः पातु नासिकाम् शङ्करात्मजः ओष्ठो वल्लीपतिः पातु जिह्वाम् पातु षडक्षरः देवसेनापतिर्दन्तान् चुबुकम् बहुलासुतः कण्ठम् तारकजित् पातु बाहून् द्वादश बाहुमान् हस्तौ शक्तिधरः पातु वक्षः पातु शिरोद्भवः हृदयम् ब्रह्मभू पातु कुक्षिम् पात्वम्बिकासुतः ऊरू पातु गजारूढो जानुनी पातु विश्वदः नाभिम् सिंहसुतः पातु कटिम् पातु हरात्मजः विशाखः पातु जङ्घे च पादौ च शिखिवाहनः सर्वाण्यङ्गानि भूते सह सप्तधातूंश्च पावकः सन्ध्याकाले निशीधिन्याम् दुस्तरे सलिलेऽपि च दुर्गमे च महारण्ये राजद्वारे महाभये चोराद्यसाध्यसम्भेदे ज्वरादिव्याधिपीडने दुष्टग्रहादिभीतौ च दुर्निमित्तादिपीडने अस्त्रशस्त्रनिपाते च पातु माम् क्रौञ्चधारणः। फलश्रुति सुब्रह्मण्यस्य कवचम् यो वा पठति मानवः तस्य तापत्रयम् नास्ति सत्यम् सत्यम् वदाम्यहम्। धर्मार्थी लभते धर्मम् काम्यार्थी कामितम् लभेत् पुत्रार्थे लभते पुत्रम् अर्धार्थी ह्यर्धमाप्नुयात् यत्र यत्र जपेन्नित्यम् तत्र तत्र स्थितो भवेत् पूजा प्रतिष्ठाकाले वाजपकाले पठेदिदम् सर्वाभीष्टप्रदम् तस्यान् महापातकनाशनम् यः पठेत् शृणुयात् भक्त्या नित्यम् देवस्य सन्निधौ सुब्रह्मण्यः प्रसादेन अपमृत्युविनाशनम् आयुरारोग्यमैश्वर्यम् पुत्रपौत्रप्रवर्धनम् इह लोके सुखी भोगे परे मोक्षमवाप्नुयात् इति कुमारतन्त्रे कौशिकप्रोक्ते महासंहितायाम् श्री सुब्रह्मण्य कवच स्तोत्रम् समाप्तः।